श्रीमन्नारायणीयं दशकम् 88 श्री सन्तानगोपालः। प्रागेवाचार्यपुत्रा हृतिनिशमनया स्वीयशत्सूनुवीक्षां कांक्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्त्वं दातुः शापात् हिरण्यान् वितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयताः पूर्वपुत्रान् मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापिततापसै समेतः। गच्छन् द्विमूर्तिरुभयो युगपन्निकेतम् एकेन भूरि विभवै विहितोपचारः अन्येन तद्दिनभृतैश्च फलौदनाद्यैः तुल्यं प्रसेदित ददात च मुक्तिमाभ्याम्। भूयोत्तद्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्द्यात् इति किल कथयन् विश्वबोधाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजदिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विदातुं परमतमपद प्रेक्षणे नेति मन्ये। नष्टा अष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकामारपार्थः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्य प्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्ष्ये कृशानुम्। मानिस्सत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तथान्याः सुरवरनगरीर्विद्यया साध्य सद्यो मोघोद्योगपतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत्। सार्धं तेन प्रतीचीं दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमतो चक्रधाम्ना निरुन्धन् चक्रांशु क्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदं ते। तत्रासीनं भुजङ्गाद्दीपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलद श्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो निमित क्षेमरूपम्। युवा मामेव द्वावधिकविवृतान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं त्रागेतान् इति खलु वितीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा। एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञवेदैः अतुलविहृतिभिः प्रीणयन्नेत्रनेत्राः
भूभारक्षेपदम्भात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रुषुतस्त्वं प्यलासीः प्रायेण द्वारवत्याम् अवृतदयितदा नारदस्त्वद्रसार्धः तस्माल्लीभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधम् भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारम् स किल जनहिता यादुनास्ते बदर्याम् सोऽयं कृष्णावतारे जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैः आश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः नारायण अखिलगुरो भगवान् नमस्ते।